यावन्तस्सोगा अवासज्यन्त तावतीरोषधयोऽन्यायन्त सा जाता पितरो विशेषानलिम्बन् तासां जिह्वारुप्यन्त्यैतते भ्रुवन् क इदमित्तमकरिति वयं भागधेयमिच्यमाना इति पितरो भ्रमन् किं वो भागधेयमिति अग्निहोत्र एव नोऽप्यस्तीत्यब्रुवन् तेभ्य एतद्भागधेयं प्रायश्चन् यद्धुत्वा निमाश्चर्यततो वैत ओषधीरस्वधयन् य एवं वेदाः वदन्ते स्मा ओषधयः ते वत्समुपावासृजन् इदं नो हव्यं प्रदापयेति सोऽभ्रवीद्वरं वृन्ते दशमारात्रिर्जताम् सदोहन् असङ्गवं मात्रा सहचराणीति तस्माद्वत्सं जातं दशरात्रिर्न दुहन्ति असङ्गवं मात्रा सहचरति वारे हृतं हस्यः तस्मात् तत्सं सन्तुष्टदयं रुद्रो घातुकः अतिः सन्दान्धयति आलीमन्वेदघातकम् हरिः ओम्।